नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 40 सर्गः। मायामृगरूपपरिग्रहनिर्बन्धः। मारीचेन तु तद्वाक्यं क्षमं युक्तं निशाचरः उक्तो न प्रतिजग्राह मर्तुकाम इवौषधम् तं पत्यहितवक्तारं मारीचं राक्षसादिवः अब्रवीत् परुषं वाक्यम् अयुक्तं कालचोदितः यत्किलैतदयुक्तार्थं मारीचमयि कथ्यते वाक्यं निष्फलमत्यर्थम् उक्तं बीजमिवोषरे त्वद्वाक्यैर्न तु मां शक्यं वेत्तुं रामस्य संयुगे पापशीलस्य मूर्खस्य मानुषस्य विशेषतः यस्त्यक्त्वा सुहृदो राज्यं मातरं पितरं तथा स्त्रीवाक्यं प्राकृतं श्रुत्वा वनमेकपथे गतः अवश्यं तु मया तस्य संयुगे करगातिनः प्राणै प्रियतरा सीता हर्तव्या तव सन्निधौ एवं मे निश्चिता बुद्धिः हृदि मारीच वर्तते न व्यावर्तयितुं शक्या सेन्द्रैरपि सुरासुरैः दोषं गुणं वा सम्पृष्टः त्वमेवं वक्तुमर्हसि अपायं वाप्युपायं वा कार्यस्यास्य विनिश्चये सम्पृष्टेन तु वक्तव्यं सचिवेन विपश्चिता उद्यताञ्जलिना राज्ञः य इच्छेद्भूतिमात्मनः वाक्यमप्रतिकूलं तु मृदुपूर्वं हितं शुभम् उपचारेण युक्तं च वक्तव्यो वसुधादिवः सावमर्दं तु यद्वाक्यं मारीच हितमुच्यते नाभिनन्दति तद्राजा मानार्हो मानवर्जितं पञ्चरूपाणि राजानः धारयन्त्यमितौ जशः अग्नेरिन्द्रस्य सोमस्य यमस्य वरुणस्य च औष्ण्यं तथा विक्रमं च सौम्यं दण्डं प्रसन्नतां धारयन्ति महात्मानः राजानक्षणदाचरम् तस्मात् सर्वास्वस्थासु मान्या पूज्या च पार्थिवाः त्वं तु धर्ममविज्ञाय केवलं मोहमास्थितः अभ्यागतं मां दौरात्म्यात् परुषं वदसीदृशं गुणदोषौ न पृच्छामि क्षमं चात्मनि राक्षस मयोक्तं तव चैतावत् सम्प्रत्यमित विक्रम अस्मिंस्तु त्वं महाकृत्ये साहाय्यं कर्तुमर्हसि शृणु तत्कर्म साहाय्ये यत्कार्यं वचनान् मम सवर्णस्त्वं मृगो भूत्वा चित्रो रजतबिन्दुभिः आश्रमे तस्य रामस्य सीताया प्रमुखे चर प्रलोभयित्वा वैदेहीं यथेष्टं गन्तुमर्हसि त्वां तु माया मृगं दृष्ट्वा काञ्चनं जातविस्मया आनयैनमिति क्षिप्रं रामं वक्ष्यति मैथिली अपक्रान्ते तु काकुस्ते दूरं गत्वाभ्युदाहर हासीते लक्ष्मणेत्येवं रामवाक्यानुरूपकं तच्छ्रुत्वा रामपदवीं सीतया च प्रचोदितः अनुगच्छति सम्भ्रान्तः सौमित्रिरभिसौहृदात् अपक्रान्ते च काकुस्ते लक्ष्मणे च यथा सुखम् आहरिष्यामि वैदेहीं सहस्राक्षसशीमिव एवं कृत्वा द्वितं कार्यं यथेष्टं गच्छ राक्षस राज्यस्यार्धं प्रदास्यामि मारीच तव सुव्रत गच्छ सौम्य शिवं मार्गं कार्यस्यास्य विवृद्धये अहं त्वानुगमिष्यामि सरतो दण्डकावनं प्राप्य सीतामयुद्धेन वञ्चयित्वा तु राघवं लङ्कां प्रतिगमिष्यामि कृतकार्यसह त्वया न चेत् करोषि मारीच
हन्मि त्वामहमद्य वै एतत् कार्यमवश्यं मे बलादपि करिष्यसि राज्ञो हि प्रतिकूलस्तः न जातु सुखमेतदे आसाद्य तं जीवितसंशयस्ते मृत्युर्ध्रुवो ह्यद्य मया विरुध्य एतद्यतावत् प्रतिगृह्य बुद्ध्या यदत्र पत्यं कुरु तत्तदा त्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे मायामृगरूपपरिग्रहनिर्बन्धो नाम 40 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।